भगवते सुदेवाय शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः जन्माद्यस्य यतोऽन्वयातितरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृतां यदा विनिमयो यत्र त्रिसर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते यत्र कृतिभिः शुश्रूषुभिः सक्षणात् निगमकल्पतरोर्गलितं फलं शुगमुखामृतदर्भसंयुधं पिबत भागवतं रसमालयं मुहुरघो रसिका भुवि भावुकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुगाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमतितीर्षतां तमोदं संसारिणां करुणयाकपुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुदस्तुन्वन्ति दिव्यस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म वासदाम्बुरधो मम भूतैर्महद्भिर्ययिमा पुरो विभुः निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृषित भगवान् भजांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेदवे तावत्रय विनाशाय श्रीकृष्णाय वयं नुमः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अध त्रिंशत्तमोऽध्यायः कपिल उवाच तस्यैतस्य जनो नूनं नायं वेदोरुविक्रमं काल्यमानो बिबलिनो वायोरिव खनावलिः यं यमर्थमुपादत्ते दुःखेन सुखहेतवे तं तं दुनोति भगवान् पुमान् शोचति यल्कृते यदध्रुवस्य देहस्य सानुबन्धस्य दुर्मतिः ध्रुवाणि मन्यते मोहात् गृहक्षेत्रवसूनि च जन्तुर्वैभव एतेऽस्मिन् यां यां योनिमनुव्रजेत् तस्यां तस्यां सलभते निर्वृतिं न विरज्यते नरगस्थोऽपि देहं वै न पुमांस्त्यक्तुमिच्छति नारक्यां निर्वृतौ सत्यां देवमाया विमोहितः आत्मजाया सुधागार पशुद्रविणबन्धुषु निरूढमूलहृदय आत्मानं बहुमन्यते सन्दह्यमान सर्वाङ्ग येषामुद्वहनादिनां कर्योदिविरदं मूढो दुरितानि दुराशयः आक्षिप्तान्द्रेन्द्रियः स्त्रीणाम् असीतीनां च मायया रघोरच्छितयालाम्पै शिशूनां कळभाषिणां गृहेषु गूढधर्मेषु दुःखतन्त्रेष्वतन्त्रितः कुर्वन् दुःखप्रतीकारं सुखवन्मन्यते गृहीम् अर्थैरापादितैर्गुर्व्या हिंसयेदस्ततश्च तान् पुष्णादि येषां पोषेण शेषभुग्याद्यदस्वयं वार्तायां लुप्यमानायाम् आरब्धायां पुनः पुनः लोभाभिभूतो निस्सत्त्वः परार्थे कुरुते स्पृहां कुटुम्बभरणाकल्पो मन्दभाग्यो वृधोद्यमः श्रिया विहीनकृपणो ध्यायन् श्वसिति मूढधीः एवं स्वभरणाकल्पं तत्कलत्रादयस्तदा नाद्रियन्ते यदा पूर्वं कीनाशा इव गोचरं तत्राप्यजात निर्वेदो म्रियमाण स्वयं हृदैः
जरयोपातवैरूप्यो मरणाभिमुखो गृहे आस्ते वदमत्योऽप्न्यस्त्यं गृहपाल इवाहरन् आमया व्यप्रदीप्ताग्निरल्पाहारोऽल्पचेष्टितः वायुनोत्क्रमकोतोरः कफः संरुद्धनाडिकः कासश्वासकृतायासः कण्डे खुरः खुरायते शयानपरिचोद्भविः परिवीदस्वबन्धुभिः वाच्यमानोऽपि न ब्रूदे कालपाशवशं गतः एवं कुटुम्बभरणे व्यापृतात्मा जितेन्द्रियः म्रियते दुददां स्वानाम् उरुवेदनयास्तदीः यमदूतौ तदा प्राप्तौ भीमौ सरभसक्षणौ स दृष्ट्वा त्रस्सहृदय शकृन्मूत्रं विमुञ्जति यादनादेह आवृत्य पाशैर्बद्ध्वा गले बलात् नयदो दीर्घमध्वानं दण्ड्यं राजबडायदां तयोर्निर्भिन्नहृदय तर्जन्नैर्जादवे पतुः पदिष्वभिर्भक्ष्यमाण आर्तोकं स्वमनुस्मरन् क्षुत्यट्परीतोर्कदवानालवानिलैः सन्दप्यमानपदितप्तवालुकैः कृच्छ्रेण पृष्ठे कषया च ताडिद चलत्यशक्तोऽपि निराश्रमोददे तत्र तत्र पदन् श्रान्तो मूर्छितः पुनरुद्धितः पदापापीयसानीद सस्मसायमसाधनं योजनानां सहस्राणि नवतिं नवचाध्वना त्रिभिर्मुहूर्तैर्बाभ्यां वाणीतः प्राप्नदो यातनाः आदीपनं स्वगात्राणां वेष्टयित्वोन्मुखादिभिः आत्ममां साधनं क्वापि स्वकृत्तं परतोऽपि वा जीवतश्चान्द्राभ्युदारः श्वश्गृध्रैर्समादने सर्पवृच्छिगदंशाध्यैर्दशद्भिश्चात्मवैशकम् कृदन्तं चावयवाशो गजादिभ्योऽभिधापनं पादनं गिरिशृङ्गेभ्यो रोदनं चाम्बुगर्तयोः यास्तामिस्रां दतामिस्रां रौरवाद्याश्च यादनाः भुङ्क्ते नरो वा नारी वा मिदः सङ्गेन निर्मिताः अत्रैव नरकस्वर्ग इति मादः प्रचक्षते या यादना वै नार क्यस्ताखि इहाप्युपलक्षिताः एवं कुटुम्बं बिभ्राण उदरं वर एव वा विसृज्येहोभयं प्रेत्य भुङ्क्ते तत्फलमीदृशम् एकप्रपद्यते द्वान्दं हि द्वेदं स्वकळभेबरं कुल कुशलते परदो व्याधो भूतद्रोगेण यद्भृतं दैवेनासादिनं तस्य शमलं निरये पुमान् भुङ्क्ते कुटुम्बपोषस्य हृदवित्त इवातुरः केवलेन ह्यधर्मेण कुटुम्बभरणोत्सुकः यादि जीवोन्दतामिस्रं चरमं तां तमसः पदम् अधस्तान्नरको लोकस्य यावदिर्यातनादयः क्रमशः समनुक्रम्य पुनरत्राव्रजेचुभिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलोपाख्याने विपाको नाम त्रिंशत्तमोऽध्यायः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते थैंक यू।